देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे अश्विनोर बाहुभ्याम अश्विनोर बाहुभ्याम पूष्णो हस्ताभ्याम अश्विनोर्भेषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि तेजसे ब्रह्मवर्चसा याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर बाहुभ्याम पूष्णो हस्ताभ्याम सरस्वत्यै भेषज्येन वीर्यायानाद्या याभिषिञ्चामि वीर्यायानाद्या याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर बाहुभ्याम पूष्णो हस्ताभ्याम इन्द्रस्येन्द्रियेण श्रियैयशसे बलायाभिषिञ्चामि श्रियैयशसे बलायाभिषिञ्चामि
अनदर्थं श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलायाभिषिञ्चामि सोमगं राजानं सोमगं राजानं सोमगं राजानं वरुणमग्नि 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 सोमगं राजानं वरुणमग्नि सोमगं राजानं वरुणमग्नि सोमगं राजानं वरुणमग्नि मन्वारभामहे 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 सोमगं राजानं वरुणमग्नि मन्वारभामहे सोमगं राजानं वरुणमग्नि मन्वारभामहे सोमगं राजानं वरुणमग्नि मन्वारभामहे आदित्यान् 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 विष्णुगुं सूर्यं विष्णुगुं सूर्यं विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् ब्रह्माणं च बृहस्पतिं ब्रह्माणं च बृहस्पतिं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् देवस्य त्वा देवस्य त्वा देवस्य त्वा सवितुः प्रसवे सवितुः प्रसवे सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे अश्विनोर् अश्विनोर् बाहुभ्याम् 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 अश्विनोर् बाहुभ्याम् अश्विनोर् बाहुभ्याम् अश्विनोर् बाहुभ्याम् पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम् अश्विनोर्वेषज्येन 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 तेजसे ब्रह्मवर्चसा तेजसे ब्रह्मवर्चसा तेजसे ब्रह्मवर्चसा याभिषिञ्चामि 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 तेजसे ब्रह्मवर्चसा याभिषिञ्चामि तेजसे ब्रह्मवर्चसा याभिषिञ्चामि तेजसे ब्रह्मवर्चसा याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् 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 पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम्
पूष्णो हस्ताभ्याम् सरस्वत्यै भेषज्येन सरस्वत्यै भेषज्येन सरस्वत्यै भेषज्येन सरस्वत्यै वैषज्येन सरस्वत्यै वैषज्येन सरस्वत्यै वैषज्येन वीर्यायानाद्या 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 याभिषिञ्चामि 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 वीर्यायानाद्या याभिषिञ्चामि वीर्यायानाद्या याभिषिञ्चामि वीर्यायानाद्या याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् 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 पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण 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 श्रियै यशसे श्रियै यशसे श्रियै यशसे बलायाभिषिञ्चामि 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 श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलाया अनर्थं श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलायाभिषिञ्चामि श्रियै यशसे बलायाभिषिञ्चामि सोमगं राजानम् सोमगं राजानम् सोमगं राजानम् वरुणमग्नि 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 सोमगं राजानं वरुणमग्नि सोमगं राजानं वरुणमग्नि सोमगं राजानं वरुणमग्नि मन्वारभामहे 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 सोमगं राजानं वरुणमग्नि मन्वारभामहे सोमगं राजानं वरुणमग्ने मन्वारभामहे सोमगं राजानं वरुणमग्ने मन्वारभामहे आदित्यान् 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 विष्णुगुं सूर्यं विष्णुगुं सूर्यं विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् आदित्यान् विष्णुगुं सूर्यम् ब्रह्माणं च बृहस्पतिं ब्रह्माणं च बृहस्पतिं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् आदित्यान् विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम्